स चन्द्रजतरा पूर्वे साध्याः सन्ति देवाः राजाधिराजाय प्रसीयसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ विश्वादश्चक्षुरोतद्विश्वातो मुखोद्विश्वातो संबाहुव्यान्धमति संपततरैर्द्यावा भूमि जनयं देव एकः ॐ एकदन्तदत्तो ग्रहाणः परमेश्वरे भगवते रामचन्द्राय नमः मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणां पदे पदे नमः सर्वहितार्थाय जगदाधारहेतवे प्रयत्नेन मया कृतः साष्टाङ्गनमस्कारान् समर्पयामि।